ఓం శ్రీ రంగనాయక స్వామి నమః. రంగనాయక స్వామి గోవింద గోవింద. రంగనాయక స్వామి గోవింద గోవింద. ऐशान्ये नवसंख्याकदर्भविष्टरेतां संस्थाप्य तन्मध्ये शङ्खचक्रगदावनमालविराजनं वासुदेवं सौभ्यर्च्य प्रार्थयेत्। तत्प्रीतये जगन्नाथः समारब्धो महोत्सवः क्रियते हि मया तस्मिन् जगत्स्थानार्चनं हरे इति हरिं सम्प्रार्थ्य हरिं यथास्थानमुद्वास्य कुण्डं चतुर्धा भ्रामयित्वा ॐ रं अग्नये नमः यज्ञं प्रतिष्ठाप्य गोविन्द గోవింద. రమారమణ గోవింద గోవింద. यज्ञं प्रतिष्ठाप्य ॐ यं वायवे नमः वायुमुद्दीप्य आर्द्रवाणिनाथवृष्टं दर्शयन् अग्निं प्रसोह्य ॐ रां सुतार्च्येर्दयाय नमः ॐ ह्रीं स्वस्तिपूर्णाय सरसे स्वाहा ॐ रूपतिष्ठपुरुषाय शिवाय वशिलो ॐ ह्रीं धूमव्यापने कवचाय हुं ॐ रौं सप्तदिक्पाय नेत्राभ्यां वशिलो ॐ रहधनुर्धराय अस्त्राय फट् ॐ आवहनीयाय नमः गार्धवत्याय नमः दक्षिणाग्नेय नमः सभ्याय नमः असदभ्याय नमः दावानाय नमः रत्नाग्नेय नमः